तस्ततो मृत्युर्विष्णुदूतैश्च पीडितः इति तेन जितो मृत्युर्मार्कण्डेयेन धीमता प्रसन्ने पुण्डरीकाक्षे नृसिंहे नास्ति दुर्लभम् मृत्युञ्जयमिदं पुण्यं मृत्युप्रशमनं शुभम् मार्कण्डेयहितार्थाय स्वयं विष्णुरुवाचः ययिदं पठते भक्त्या त्रिकालं नियतः शुचिः नाकाले तस्य मृत्युः स्यान्नरस्याच्युतचेतसः हृत्पद्ममध्ये पुरुषं पुराणं नारायणं शाश्वतमादिदेवम् संचिन्त्य सूर्यादपि राजमानं मृत्युं स योगी जितवांस्तदैव उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्।